मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं ज्ञाप्रातिपदिकात् इति सूत्रम् अभवदिति मन्ये। तस्य चिन्तनादिकं नोक्तवन्तः, अनन्तरं वदन्तु। इदानीं पाठं तु करोमि, आरम्भं करोमि। अग्रिमसूत्रं वर्तते सौजसमौच्चष्टाभ्यां विस्ङेभ्यां व्यस्ङसिभ्यां व्यस्ङसोसां ञोस्सुपु इति। उच्चारणं तु ज्ञायते खलु? अत्र इदं सूत्रम् अत्र प्रथमतः अस्य सूत्रस्य विग्रहवाक्यम् एवं वर्तते। सुश्च औश्च जस् च अं च औट् च शस् च टाश्च भ्यां च भिस् च ङेश्च भ्यां च भ्यस् च ङसिश्च भ्यां च भ्यश्च ङस् च ओश्च आं च ङिश्च ओश्च सुप् च एतेषां समाहारः इति समाहारद्वन्द्वसमासः अत्र स्वीकृतः वर्तते। तथा च स्वौजसमौच्चष्टाभ्यां विस्ङेभ्यां व्यस्ङसिभ्यां व्यस्ङस् ओस् आं ञोस् सुप् इति सूत्रं सम्पद्यते। अत्र केचन इतरेतरयोगद्वन्द्वसमासमपि अङ्गीकुर्वन्ति। इतरेतरद्वन्द्वसमास अङ्गीकरणे तावत् तत्र सुप् इति प्रथमा एकवचने न तिष्ठति, परन्तु सुपः इति बहुवचनं तत्र आवश्यकं भवति। परन्तु तत्रापि किं वदन्ति, सौत्रत्वात् बहुवचनस्य लुक् कृतः इति केचन एवं वदन्ति। परन्तु नागेशभट्टः इति महान् वैयाकरणः सः खण्डनं कृत्वा एवं वदति, अत्र समाहारद्वन्द्वः एव साधु इति वदति। तत्र भवतु नाम। अत्र सूत्रस्य अयमर्थः भवति। इदानीं ङन्तात् ङन्तात् प्रातिपदिकाच्च परे, एवं खलु? ङन्तात् आबन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः स्युः इति। इतः पूर्वं तावत् अस्माभिः व्याख्यानं कृतं वर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इति एतानि सूत्राणि आपञ्चमपरिसमाप्तेः अधिकारः इति, अधिकारोऽयम् इति व्याख्यानं कृतं वर्तते। तथा च अत्र अग्रे तावत् एतानि सूत्राणि अनुवर्तन्ते। तदेव तत्र ङन्तात् ज्ञाप्रातिपदिकादित्यस्यैव ङन्तात् आबन्तात् प्रातिपदिकात् इति अनुवृत्तं वर्तते। अनन्तरं किं वर्तते, स्वादयः इति अत्र सूत्रे विद्यमानप्रत्ययाः एव स्वादयः इति कथ्यते। तस्य स्वादयः इत्यस्य परश्च इति विशेषणं भवति। परश्च इति विशेषणं भवति। अतः किं भवति तत्र, अर्थात् स्वादयः परश्च इत्युक्ते परे भवन्ति इत्यर्थः। परे भवन्ति, तदेव परे स्वादयः स्युः इति। प्रत्ययः इत्यपि सूत्रम् अनुवर्तते। तथा च स च अर्थात् ते च स्वादयः प्रत्ययसंज्ञकाः अपि भवन्ति इति सूत्रार्थः सम्पद्यते। अवगतं वा भोः? आम्, भवतु। अनन्तरम् अत्र नास्ति विशेषः अस्मिन् सूत्रे कोऽपि। तत्र अनन्तरं किं वाक्यं, सुङस्योः उकारेकारौ जषटङपाश्च इतः इति वदति दीक्षितकारः। अर्थात् दीक्षितेन अत्र सिद्धान्तकौमुद्यां लिखितं वर्तते, सुङस्योः इकार उकारौ
जषटङपाश्च इतः इति। अयं भावः अस्य सु ङसि इत्यनयोः यौ इकार उकारौ वर्तेते तौ इतः भवन्ति इत्यर्थः। सु इत्यत्र सकारोत्तर उकारः श्रूयते खलु, किं भो? अनन्तरं ङसि इत्यत्रापि इकारः श्रूयते, सकारोत्तर इकारः, सोऽपि एवञ्च सु इत्यत्र उकारः, ङसि इत्यत्र इकारः। अत्र सु ङसि इत्यनयोः यौ इकार उकारौ वर्तेते तौ इतः भवन्ति इत्यर्थः। तौ इतौ स्तः इति। एवमेव जषटङपाश्च इति वदति। जषटङपाश्च इत्यत्र तावत् जस् शस् अर्थात् सु औ जस् इत्यस्ति, अनन्तरम् अम् औट् शस् इत्यस्ति। तत्र विद्यमान जकारस्य जकारस्य एवं शकारस्य च इत्संज्ञा भवति, तावपि इतौ भवतः इत्यर्थः। एवमेव टा इत्यस्ति जषटङपाश्च इत्यत्र टा इति औट् इत्यत्र विद्यमान टकारः, अम् औट् शस् इति, अम् औट् इत्यत्र विद्यमान टकारः। एवमेव टाभ्यां बिस् इत्यत्र विद्यमान टकारः, तावपि अर्थात् औट् इत्यत्र टा इत्यत्र विद्यमान टकारः अपि इत्संज्ञकः भवति। एवमेव जषटङ ङ इत्यस्ति। ङ इत्यत्र तावत् चतुर्थी विभक्तौ प्रथमवचनम् अर्थात् एकवचने विद्यमान ङे इत्यत्र ङकारः, पञ्चम्यामपि ङसि इत्यत्र विद्यमान ङकारः, एवं षष्ट्यां ङस् इत्यत्र विद्यमान ङकारः, ङि इति सप्तम्यां विद्यमान ङकारः इत्येतेषां ङकाराणाम् इत् भवति इत्यर्थः। तथा च ङसि इत्यत्र इकारस्तावत् अर्थात् सु इत्यत्र उकारः, एवमेव ङसि इत्यत्र विद्यमान इकारः तावत् उपदेशे अजनुनासिक इत् इति सूत्रेण इत्संज्ञकः भवति, सः इत्संज्ञकः भवति। अनन्तरं तावत् तत्र किं भवति, अनन्तरं तावत् किं भवति इत्युक्ते तत्र जषटङपाश्च इत्यत्र जकारस्य शकारस्य एतेषामपि इत्संज्ञा भवति इत्युक्तवन्तः। तत्र किं प्रमाणम् इत्युक्ते अग्रे वक्ष्यति, अग्रे चुटु इति एवमेव लशक्वतद्दिते इत्यादि सूत्राणि अग्रे आगच्छन्ति। भवतु नाम। तथा च इदानीम् एते इतः भवन्ति इति वक्ति दीक्षितमहोदयः। एवम् अनन्तरं किं वर्तते, किं सूत्रं वर्तते अनन्तरं विभक्तिश्च इति वा? विभक्तिश्च इति सूत्रं वर्तते, अत्र नास्ति विशेषः। अनन्तरं विभक्तिश्च इति किं भो तत्र ते आगतवन्तः इति मन्ये, तत्र लिङ्क् मध्ये आगन्तुं शक्यते वा पश्यन्तु। एकदा ते काल् कुर्वन्तः सन्ति। तत्र यद्यपि यूट्यूब् मध्ये स्थापितवान् अहं ज्ञाप्रातिपदिकादिति पर्यन्तं पाठं कृतवान्। इदानीम् अन्यत् सूत्रम् अग्रिमसूत्रं वर्तते स्वौजसमौट् चष्टाभ्यां बिस् ङेभ्यां बेस् ङसिभ्यां बेस् ङसोसां ङोस्सुप् इति। तत्र विग्रहवाक्यादिकं द्रष्टुं शक्यते। सुश्च औश्च जश्च इति समाहारद्वन्द्वसमासः अत्र आश्रितः वर्तते। अनन्तरं तत्र सूत्रार्थः एवं भवति,
ञन्तात् आबन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः स्युः इति। तत्र पूर्वम् आपञ्चमपरिसमाप्तेः अधिकारोऽयम् इति व्याख्यानं कृतमासीत्। प्रत्ययः परश्च ज्ञाप्प्रतिपदिकात् इति सूत्राणि तावत्पर्यन्तम् अधिकारसूत्राणि इति। तथा च तेषाम् अनुवृत्तिः भवति। तदेव ञन्तात् आबन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः इति। अर्थात् स्वादयः प्रत्ययाः परत्वेन भवन्ति, ते च प्रत्ययसन्नकाः भवन्ति इति तत्र व्याख्यानं कृतम्। एवं दीक्षितमहोदयः अत्र सिद्धान्तकौमुद्याम् एवं लिखति, सुङस्योः इकारोकारो जषटङपाश्च इतः इति। अर्थात् सु इति प्रत्ययः वर्तते, सु औजस् इत्यत्र सु प्रत्ययः। एवं ङसि इत्यत्र पञ्चम्यां तावत् ङसि इति प्रत्ययः वर्तते। तत्र विद्यमान इकार उकारौ अर्थात् सकारोत्तर उकारः, एवं ङसि इत्यत्र विद्यमान सकारोत्तर इकारः, एतौ इतौ स्तः इति। तत्र उपदेशे अजननासिक इति सूत्रेण इत्सम्नकः भवति इति। तत्र इत्सम्नायां सत्यं तस्य प्रयोजनं किम् इत्युक्ते लोपः भवति, अनुबन्धलोपः, अर्थात् तस्य लोपः इति सूत्रेण लोपः भवति। एवं जषटङपाश्च, जषटङपाश्च इत्युक्ते सु औ जस् इत्यत्र जस् इत्यत्र विद्यमान जकारस्यापि, एवं शस् इत्यत्र अम्मौट् शस् इत्यत्र विद्यमान शकारस्य, एवं टा इत्यत्र औट् इत्यत्र विद्यमान टकारः, टाभ्यां विस् इत्यत्र टकारः। एवमेव जषटङ पा, पा इत्युक्ते सुपु इत्यत्र विद्यमान पकारः, जषटङ पाश्च इतः इति। एते इत्सम्नकाः भवन्ति इत्यर्थः। एवं ङ इत्युक्ते ङे इत्यत्र विद्यमान, ङसि इत्यत्र विद्यमान, ङस् इत्यत्र विद्यमान, एवं ङि इत्यत्र विद्यमान ङकारः इत्सम्नकः भवति, अर्थात् अनुबन्धलोपः भवति इत्यर्थः इति। अनन्तरं सूत्रं वर्तते विभक्तिश्च इति। विभक्तिश्च इति सूत्रं वर्तते। अनन्तरं तत्र विभक्तिश्च इति सूत्रं तावत् किं वक्ति, सुप्तिङौ विभक्तिसंज्ञौ स्तः इति। सुप्तिङौ विभक्तिसंज्ञौ स्तः इति। अत्र सुप्तिङौ इत्यत्र यद्यपि विभक्तिश्च इत्यस्ति, चकारः अत्र किं करोति, समुच्चयार्थकः इति वदन्ति खलु। अर्थात् न केवलं सुप्रत्ययः अपि च इदमपि, अर्थात् तिङ् प्रत्ययः अपि विभक्तिसंज्ञकः भवति इति सूत्रार्थः भवति। तत्र सुप्तिङौ विभक्तिसंज्ञौ स्तः इति। तत्र इदानीं वदति अयं दीक्षितमहोदयः, तत्र सु औ जस् इत्यादीनां त्रिकाणां प्रथमादयः सप्तम्यन्ताः प्राचां संज्ञाः इति। यद्यपि सु औ जस् इत्यस्ति एते प्रत्ययाः, एतेषां प्रत्ययानां कृते यद्यपि तत्र किमिति प्रथमा इति संज्ञा वर्तते, प्रथमा विभक्तिः, अम् औक्षस् इति द्वितीया विभक्तिः इत्यादि संज्ञा वर्तते। परन्तु अस्माकं व्याकरणशास्त्रे तावत् कुत्रापि एतेषां कृते इयं संज्ञा वर्तते इति न कण्ठतः उक्तवन्तः, कण्ठतः कुत्रापि नोक्तवन्तः। तथापि तत्र कथम् इयं संज्ञा भवति इति प्रश्ने कृते तत्र वदति, भोः पश्यतु, अत्र सु औ जस् इति त्रिकाणाम्, अर्थात् त्रिकाणाम् इत्युक्ते प्रत्ययत्रयाणाम्, अर्थात् त्रिसमुदायानाम् इत्यर्थः। त्रिसमुदायानाम् अर्थात् सु औ जस् इति एकः समुदायः, अम् औक्षस् इति अपरः समुदायः। एवं त्रिकाणाम् इत्युक्ते प्रत्ययानाम्, अर्थात् एतेषां त्रयप्रत्ययानां कृते इयं संज्ञा तावत् महर्षिपाणिनिः वर्तते खलु, तस्यापि प्राचीनाः आचार्याः प्रथमादिसंज्ञा वर्तते इति उक्तवन्तः। अतः तेषामेव संज्ञा अत्रापि व्यवहारः क्रियते इति।
तत्र तदेव लिखति दीक्षितमहोदयः। पश्यतु किमित्युक्ते तत्र सु औजस् इत्यादीनां त्रिकाणां प्रथमादयः सप्तम्यन्ताः प्राचां संज्ञाः, अर्थात् आहत्य तत्र एकविंशतिप्रत्ययाः सन्ति। एकविंशतिप्रत्ययाः सन्ति चेत् यदि तत्र त्रिकाणां समुदायं कुर्मः चेत् कति भवन्ति? सप्त भवन्ति। सप्त अर्थात् सप्तानां, तदेव उक्तवन्तः, सप्तम्यन्ताः प्राचां संज्ञाः, अर्थात् प्रथमा द्वितीया तृतीया इति संज्ञा। ताभिः इहापि व्यवहारः इति, अत्रापि ताभिः एव व्यवहारः क्रियते इत्यर्थः। अवगतमिति मन्ये। एवं वा? आं सत्यं, भवत्येव तिङ् प्रत्ययस्यापि विभक्ति इति संज्ञा भवति। कुतः इत्युक्ते यदि तिङ् प्रत्यय अग्रे तावत् किमुच्यते इत्युक्ते जसादिप्रत्ययस्य, यद्यपि अयं प्रश्नः भवति, सु औ जस् इत्यत्र जस् इत्यत्र तावत् सकारः वर्तते, अम् औट् इत्यत्रापि सकारः वर्तते, एवञ्च अम् औट् इत्यत्र अम् इत्यत्र मकारः अपि वर्तते। तथा च तस्य मकारस्य सकारस्य एतेषां सर्वेषामपि हलन्त्यम् इति सूत्रेण इत्सं न भवति खलु। कुतः इत्युक्ते उपदेशे अन्त्यं हलि इत्स्यात् इत्येव खलु उक्तवन्तः, सत्यं वा? तथा च यथा अत्र इत्संज्ञकः भवति तद्वत् तिप् तस् जि मिब् वस् मस् इत्यत्र मिब् वस् मस् इत्यत्रापि वस् इत्यत्र विद्यमानसकारस्य मस् इत्यत्र विद्यमानसकारस्यापि हलन्त्यं सूत्रेण इत्संज्ञा प्राप्तिः वर्तते। एवञ्च इत्संज्ञायां सत्यां तत्र तस्य लोपः इति लोपः अपि स्यात्। अतः तन्निवारणार्थं यदि तत्र लोपः स्यात् तत्र भवामि भवावः इति विसर्गः न श्रूयेत। सत्यं वा कृष्णमहोदय? तथा च तत्र निषेधार्थं तावत् विभक्तिसंज्ञा आवश्यका। अतः विभक्तिसंज्ञायां सत्याम् अग्रे किञ्चित् सूत्रं वक्ति, तत्र अग्रे एव आगच्छति, न विभक्तौ तु स्माः इति। विभक्तिस्ताः तवर्गसमाः न इतः इति। तवर्गः एवं सकारः मकारः इत्संज्ञकः न भवति इति निषेधः क्रियते। एवं न विभक्तौ तु स्माः इति सूत्रेण निषेधः क्रियते, तस्य निषेधः क्रियते। निषेधात्मके अस्मिन् सूत्रे विभक्ति इति पदमस्ति, विभक्ति इति पदमस्ति, तदर्थं विभक्तिज्ञानम् अपेक्षते। अतः विभक्तिज्ञानाय विभक्तिसंज्ञाम् आह विभक्तिश्च इति। सुप्तिङौ विभक्तिसंज्ञौ स्तः इति सूत्रार्थः। अत्र चकारग्रहणस्य फलं तावत् एवं वर्तते, विभक्तिश्च इति सूत्रे चकारग्रहणं किमर्थम् इति। एवं जिज्ञासायाम् एवम् उच्यते, यद्यपि अत्र आकडारादेका संज्ञा इति सूत्रस्य अधिकारः वर्तते, तथापि समुच्चयार्थचकारग्रहणसामर्थ्यात् एकसंज्ञाधिकारे अपि पुरुषवचनसंज्ञाभ्यां विभक्तिसंज्ञायाः समावेशः भवति। अतः पुरुषवचनसंज्ञाभ्यां समावेशार्थं चकारग्रहणं कृतं वर्तते इत्यर्थः। तत् जानन्ति खलु, आकडारादेका संज्ञा इति लघुकौमुद्यामेव आगच्छति। सूत्रे चकारग्रहणाभावे पर्यायेण तिस्रः संज्ञाः स्युः इति भावः भवति। अर्थात् आकडारादेका संज्ञा इति जानन्ति वा सूत्रं? तत्र किं वदति, आकडारादेका संज्ञा इत्यत्र कडाराः कर्मधारयः इति सूत्रं वर्तते। जानन्ति वा, श्रुतवन्तो वा सूत्रं? तत्र किं वक्ति इत्युक्ते, यद्यपि संज्ञाद्वयं भवति चेत् तत्र एका एव संज्ञा भवति इति तत्र निर्धारणं कृतं वर्तते। अत्रापि किं भवति, इदानीं विभक्तिश्च इति विभक्तिसंज्ञा विहिता वर्तते। एवमेव तत्र पुरुषसंज्ञा, अर्थात् प्रथमपुरुषः, द्वितीयपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इति
पुरुषसंज्ञा अपि तत्र विहिता वर्तते तस्मिन्नेव अर्थात् आकडार कडार कर्मधारे इति सूत्राधिकारे तथा च तत्र तिङ् प्रत्ययानां कृते एका एव संज्ञा भवति अर्थात् विभक्ति इति संज्ञा वा पुरुषादिसंज्ञा वा भवति इति प्रश्नः तथा च एक एव संज्ञा भवति चेत् तत्र पुरुषसंज्ञा एव भवति इति स्वीकृते विभक्तिसंज्ञा न भवति तथा च तत्र वस् मस् इत्यत्र विद्यमानसकारस्य लोपः स्यात् अतः तत्र चकारस्य ग्रहणे कृते यद्यपि चकारस्य आवश्यकता नास्ति तथापि कृतवन्तः इति कृत्वा तस्य प्रयोजनं किमपि वक्तव्यं किं तत् प्रयोजनम् इत्युक्ते अत्र यद्यपि आकडारादेका संज्ञा इति सूत्रस्य अधिकारः वर्तते तथापि समुच्चयार्थः चकारः तस्य ग्रहणसामर्थ्यात् एकसंज्ञाधिकारे अपि तत्र विभक्तिसंज्ञा अपि भवति इत्यभिप्रायः अवगतं वा भोः आं सत्यं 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 भवतु तत्र नास्ति अत्रापि विशेषः नास्ति अनन्तरं किं वर्तते इत्युक्ते सुपः इति सूत्रं वर्तते सुपः इति सुपः त्रीणि त्रीणि वचनान्येकशः एकवचन द्विवचन बहुवचन संज्ञानि स्युः इति अत्र सुपः इति सूत्रं वर्तते सुपः इति अत्र सुपः इति इत्यत्र एवं वर्तते पश्यतु यद्यपि तिङः त्रीणि त्रीणि सुपः तिङः त्रीणि त्रीणि इति सूत्रं वर्तते किञ्चित् तत्र तिङ् प्रत्ययाधिकरणे तिङधिकरणे आगच्छति तत् सूत्रं तिङः त्रीणि त्रीणि इत्यादि सूत्रं तत्र त्रीणि त्रीणि इत्यनुवर्तते त्रीणि त्रीणि इति एवमेव तान्येकवचन द्विवचन बहुवचनान्येकशः इत्यपि सूत्रं वर्तते तत्र तानि इति पदं त्यक्त्वा अन्यत् सर्वमपि अत्र अनुवृत्तं वर्तते तथा च तत्र एवं सूत्रार्थः भवति तिङः इति त्यक्तं वर्तते तिङः त्रीणि त्रीणि इत्यत्र त्रीणि त्रीणि इत्यनुवर्तते सुपः इत्यस्ति तत्र अतः सुपः त्रीणि त्रीणि वचनानि एकशः एकवचन द्विवचन बहुवचन संज्ञानि स्युः इति सुपः त्रीणि त्रीणि इति वीप्सायां वर्तते तत्र त्रीणि त्रीणि इति तथा च त्रीणि त्रीणि अर्थात् सु औजस् इति त्रीणि अम् औक्षस् इति त्रीणि एतानि त्रीणि त्रीणि तावत् एकैकशः अर्थात् तिसॄणां मध्ये विद्यमान सु इत्यस्य एकवचनम् इति संज्ञा औ इत्यस्य द्विवचनम् इति संज्ञा एवं जस् इत्यस्य बहुवचनम् इति संज्ञा इति तत्र संज्ञा भवति इत्यर्थः अवगतं वा भोः एवं संज्ञा भवति इति सूत्रार्थः लभ्यते एवञ्च अत्र तथा च अत्र किं भवति इत्युक्ते इदानीम् अनेन सूत्रेण एकवचन द्विवचन बहुवचन संज्ञानि एकैकशः इत्युक्तवन्तः एकैकशः इत्युक्ते त्रीणि त्रीणि एकैकशः अर्थात् त्रयाणां मध्ये विद्यमान सु इत्यस्य एवं औ इत्यस्य जस् इत्यस्य प्रत्येकम् एते संज्ञाः भवन्ति एताः संज्ञाः भवन्ति इत्यर्थः तथा च एकवचन द्विवचन एवमेव द्वितीया विभक्तौ अपि अम् औक्षस् इत्यत्र विद्यमान अम् इत्यस्य एकवचनमिति संज्ञा औ इत्यस्य द्विवचनमिति एवमेव शस् इत्यस्य एवमेव तत्र एकविंशति प्रत्ययानां कृते प्रत्येकं त्रीणि त्रीणि प्रत्येकम् एते संज्ञकाः भवन्ति इत्यर्थः एवं सूत्रार्थः अत्रापि नास्ति विशेषः अनन्तरं द्वेकयोर्द्विवचनैकवचने इत्यस्ति सूत्रं द्वेकयोर्द्विवचनैकवचने इति अत्र द्वित्वैकत्वयोः एते स्तः इति सूत्रार्थः द्वित्वैकत्वयोः
यद्यपि पश्यन्तु द्वेकयोः द्विवचनैकवचने इत्यस्ति सूत्रं, द्वेकयोः द्विवचनैकवचने इति सूत्रं तावत् तत्र द्वेकयोः इत्युक्ते कः अर्थः? द्वे इत्युक्ते द्वित्वविशिष्टः व्यक्तिः इति अर्थः। एवम् एक इत्युक्ते एकत्वविशिष्टः व्यक्तिः इत्यर्थः। तथा च द्वित्वविशिष्टः व्यक्तिः एवम् एकत्वविशिष्टः व्यक्तिः इति आहत्य कति अभवत्? तत्र द्वित्वविशिष्टव्यक्तिः एवम् एकत्वविशिष्टः व्यक्तिः, अर्थात् द्वित्वविशिष्टव्यक्तिः नाम कति भवति? एकस्यां व्यक्तौ तावत् द्वित्वं भवति वा? त्रयः भवति। तथा च तर्हि द्वेकयोः इति कथं? द्वेकयोः इति द्विवचनं कथम्? अवगतं वा? अर्थात् आहत्य कति भवति? त्रयः भवति चेत् तर्हि बहुवचनं खलु तत्र आवश्यकं? भवतु नाम अहं तु वदामि इदानीं रामौ वर्तेते अनन्तरं रामः एकः वर्तते, आहत्य कति? रामाः इति खलु भवति, त्रयः भवति खलु? बहुवचनं खलु भवति। एवमेव अत्रापि द्वि अर्थात् द्वित्वविशिष्टः व्यक्तिः नाम द्वौ भवति, एवमेव एकत्वविशिष्टः व्यक्तिः एकः, आहत्य मिलित्वा कति भवति इत्युक्ते त्रयः भवति। तर्हि द्वेकयोः इति द्विवचनं कथं भवति? तत्र बहुवचनं खलु आवश्यकम् इत्युक्ते अत्र इदं समाधानं भवति। तत्र यद्यपि द्वित्वविशिष्टः व्यक्तिः इति न अर्थः, अत्र भावप्रधाननिर्देशः कृतः वर्तते। भावप्रधाननिर्देशः अर्थात् भावप्रधाननिर्देशः इत्युक्ते अर्थात् भावः प्रधानः यस्मिन् शब्दे भावः एव प्रधानः भवति, तादृशः शब्दः भावप्रधानशब्दः इत्युच्यते। भावः इत्युक्ते धर्मः इत्यर्थः। अर्थात् अत्र द्वि इत्युक्ते द्वित्वविशिष्टव्यक्तिः अस्माभिः न स्वीकृतः वर्तते, अपि तु द्वि इत्युक्ते द्वित्वरूपधर्मः स्वीकृतः वर्तते। एवमेव एक इत्युक्ते एकत्वरूपधर्मः स्वीकृतः वर्तते, न तु एकत्वविशिष्टव्यक्तिः स्वीकृतः। तथा च इदानीं तावत् नास्ति पूर्वोक्तदोषः। कुतः इत्युक्ते द्वित्वं तावत् एकमेव, धर्मः एकमेव खलु। अर्थात् भवति एवं कृष्णेपि द्वित्वं वर्तते, उभौ इत्युक्ते द्वित्वं वर्तते, द्वित्वम् उभयत्रापि एकमेव, एवं खलु। तथा च द्वित्वम् एवं एकत्वम् इति तत्र समासः क्रियते चेत् तत्र द्वेकयोः इति द्विवचनं भवति इदानीम्। अर्थात् भावप्रधानमाश्रित्य अत्र समासः कृतः वर्तते इति कृत्वा तत्र द्वि इत्यस्य द्वि च एकश्च द्वेकौ तयोः द्वेकयोः इति समासः भवति इत्यर्थः। तथा च द्वेकयोः द्विवचनैकवचने अर्थात् यत्र द्वित्वं विवक्ष्यते तत्र द्विवचनप्रत्ययः, यत्र एकत्वं विवक्ष्यते तत्र एकवचनप्रत्ययः, एवं प्रत्ययाः भवन्ति इति सूत्रार्थः। द्वित्वैकत्वयोः एते स्तः
अर्थात द्वित्वविवक्षायां तावत् द्विवचनप्रत्ययः, एकत्वविवक्षायां तावत् एकवचनप्रत्ययः भवति। परन्तु बहुवचनं नोक्तवन्तः खलु इत्युक्ते बहुषु बहुवचनम्, अत्रापि बहुत्वे इत्येव अर्थः। बहुत्वे एतत् स्यात् इति। तथा च रामः इति रूपं सिद्ध्यति। इदानीं रामः इति रूपं कथं सिद्ध्यति इत्युक्ते रामः इत्यत्र राम इति शब्दस्वरूपं वर्तते। राम इत्यस्य प्रथमतः प्रातिपदिकसंज्ञा वर्तते वा? केन सूत्रेण? किं भोः, तेन सूत्रेण प्रातिपदिकसंज्ञा वर्तते? एवं खलु। राम इति रमुक्रीडायाम् इति धातुः, तस्य घञ् प्रत्ययः भवति। एवञ्च अर्थवत् सूत्रेण तावत् तत्र प्रत्ययभिन्नं प्रत्ययान्तभिन्नम् इत्युक्तत्वात् तेन सूत्रेण न भवति, अपि तु कृत्तद्धितसमासाश्च इति सूत्रेण भवति। अनेन सूत्रेण प्रातिपदिकसंज्ञायां सत्याम् अनन्तरं किं भवति? ज्ञाप्रातिपदिकात् इति अधिकारसूत्राणि वर्तन्ते। अनन्तरम् अनेन सूत्रेण द्वेकयोर्द्विवचनैकवचने इति सूत्रेण यदा तावत् एकत्वविवक्षा वर्तते तदा एकवचनं प्रत्ययः एकवचनप्रत्ययः भवति। तथा च एकवचनप्रत्ययः नाम तस्य एकवचनम् इति संज्ञा तावत् कस्य विद्यते इत्युक्ते सुपः इत्यत्र तावत् सुपः त्रीणि त्रीणि एकैकशः एकवचन द्विवचन इत्यादि संज्ञा विहिता वर्तते। तथा च सु इत्यस्य किं वर्तते? एकवचनम् इति संज्ञा वर्तते, सः प्रत्ययः आगच्छति। तथा च राम सु इति भवति। राम सु इत्यवस्थायां सु इत्यत्र विद्यमान सकारोत्तर उकारः उपदेशे अजनुनासिक इत् इति सूत्रेण इत्संज्ञकः भवति। अनन्तरम् अनुबन्धलोपः, तस्य लोपः इति। तथा च तत्र किं भवति? सु इत्येव तिष्ठति। राम सु इत्यवस्थायां पूर्वमेव पठितवन्तः भवन्तः ससजुषोरुः इति सूत्रेण ऋत्वं भवति। ऋत्वे सति किं भवति? तस्य विसर्गः भवति। विसर्गः केन सूत्रेण भवति? खरवसानयोः विसर्जनीयः इति खरि अवसाने च रेफस्य विसर्गः इत्युक्तत्वात् तत्र विसर्गः भवति अनेन सूत्रेण। तथा च विसर्गे सति रामः इति रूपं सिद्ध्यति। अवगतं वा? अनन्तरं रामौ इति रूपं भवति। तत्र सरूपाणाम् एकशेष एकविभक्तौ इति किञ्चित् सूत्रं वक्ति। तत्र किञ्चित् व्याख्यानं वर्तते तस्मिन् सूत्रे, श्वः पश्यामः। भवतु। मानसमहोदय।